अक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। विहान सिद्धः अस्ति वा? आम् सर्। एकनिमिषम्। सर्वे कृपया वीडियो ऑन कुर्वन्तु। प्लीज स्विच ऑन द वीडियोस। उत्तमम्। I am very happy to see all of you. सुप्रभातम। राम राम राम। एक्सलेंट। हाँ, अथ पाणिनीय सूत्र पाठे अष्टमाध्याये प्रथमः पादः। अथ पाणिनीय सूत्रपाठे अष्टमाध्याये प्रथमः पादः। अथ पाणिनीय सूत्रपाठे अष्टमाध्याये प्रथमः पादः। सर्वस्य द्वे सर्वस्य द्वे सर्वस्य तस्य परमां रेडितम् तस्य परमां रेडितम् तस्य परमां रेडितम् अनुदात्तञ्च अनुदात्तञ्च नित्यवीप्सयोः नित्यवीप्सयोः परेर्वर्जने परेर्वर्जने प्रसमुपोदः पादपूरणे प्रसमुपोदः पादपूरणे उपर्यध्य धसस्सामीप्ये धसस्सामीप्ये उपर्यध्यधसस्सामीप्ये उपर्यध्यधसस्सामीप्ये वाक्यादेः आमन्त्रितस्य ओ स्क्रीन शेयर न कृतवान् वा? ओ क्षम्यताम्, अहं चिन्तितवान् स्क्रीन शेयर कृतवान् इति। क्षम्यताम्। इदानीं स्क्रीन दृश्यते वा? आम् सर्। वाक्यादेः आमन्त्रितस्य असूयासम्मति कोपकुत्सन भर्त्सनेषु एकं बहुव्रीहिवत् आबाधे च कर्मधारयवत् उत्तरेषु प्रकारे गुणवचनस्य अकृच्छ्रे
अकृच्छ्रे अकृच्छ्रे प्रियसुखयोः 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 अन्यतरस्याम् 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 यथा स्वे यथा स्वे यथा स्वे यथा तथं यथा यथं यथा यथं यथा यथं द्वन्द्वं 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 रहस्यमर्यादा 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 वचनव्युत्क्रमण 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 यज्ञपात्रप्रयोगाभि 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 यज्ञपात्र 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 प्रयोगाभिव्यक्तिषु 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 पदस्य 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 पदात् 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 अनुदात्तम् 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 सर्वमपादादौ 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 आमन्त्रितस्य च आमन्त्रितस्य च आमन्त्रितस्य च युष्मदस्मदोः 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 षष्ठी चतुर्थी षष्ठी चतुर्थी षष्ठी चतुर्थी द्वितीयास्थयोः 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 वान्नावौ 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 बहुवचनस्य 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 वस्नसौ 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 ते मयावेकवचनस्य ते मया वेकवचनस्य ते मया वेकवचनस्य त्वामौ द्वितीयायाः त्वामौ द्वितीयायाः त्वामौ द्वितीयायाः न च वा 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 हा हैव युक्ते हा हैव युक्ते हा हैव युक्ते पश्यार्थैः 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 पश्यार्थैश्च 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 अनालोचने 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 सपूर्वायाः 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 प्रथमाया विभाषा प्रथमाया विभाषा प्रथमाया विभाषा तिङो गोत्रादीनि तिङो गोत्रादीनि तिङो गोत्रादीनि कुत्सनाभीक्ष्ण्ययोः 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 तिङस्तिङः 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 न लुट् न लुट् न लुट् तत् तिङस्तिङः नास्ति तत् तिङतिङः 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 न लुट् न लुट् न लुट् निपातैः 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 यद्यदि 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 हन्त कुविन् हन्त कुविन्
हन्त कुविं नेच चेच नेच् चेच् नेच् चेच् चन् कच्चित् चण् कच्चित् चण् कच्चित् यत्र युक्तं यत्र युक्तं यत्र युक्तं नः प्रत्यारम्भे नः प्रत्यारम्भे नः प्रत्यारम्भे सत्यं प्रश्ने सत्यं प्रश्ने सत्यं प्रश्ने अङ्ग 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 अप्रातिलोम्ये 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 हि च हि च छन्दस्यनेकमपि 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 साकाङ्क्षं साकाङ्क्षं यावद्यथाभ्यां पूजायां नानन्तरम् पूजायान्नानन्तरम् उपसर्गव्यपेतञ्च उपसर्गव्यपेतञ्च तु पश्य तु पश्य पश्यताहैः पश्यताहैः पूजायाम् अहो च शेषे विभाषा पुरा च परीप्सायाम् नन्विति अनुज्ञैषणायाम् किङ्क्रिया प्रश्ने अनुपसर्गमप्रतिषिद्धम् लोपे विभाषा ये हि मन्ये प्रहासे लृट् जात्वपूर्वम् किंवृत्तञ्च चिदुत्तरम् आहो उताहो चानन्तरम् शेषे विभाषा गत्यर्थ लोटालृट् न चेत् कारकं सर्वाण्यत् लोट् च विभाषितम् सोपसर्गमनुत्तमम् हन्त च आम एकान्तरम्
आम एकान्तरम् आम एकान्तरम् आमन्त्रितम् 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 अनन्तिके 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 यद्धितु परं छन्दसि यद्धितु परं छन्दसि यद्धितु परं छन्दसि चनचिदिव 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 गोत्रादि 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 तद्धिताम्रेडितेषु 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 आगतेः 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 तत्र एकनिमिषं तद्धिताम्रेषु आगतेः it is not in the website it is given as just आगतेः तद्धिताम्रेडितेषु अगतेः तद्धिताम्रेडितेषु अगतेः तद्धिताम्रेडितेषु अगतेः चादिषु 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 चवायोगे प्रथमा चवायोगे प्रथमा चवायोगे प्रथमा हेति क्षियायाम् हेतिक्षियायाम् हेतिक्षियायाम् अहेति विनियोगे च अहेति विनियोगे च अहेति विनियोगे च चाहलोप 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 ये वेत्यवधारणम् एवेत्यवधारणम् एवेत्यवधारणम् चादिलोपे विभाषा चादिलोपे विभाषा चादिलोपे विभाषा वैवावेति च छन्दसि वैवावेति च छन्दसि वैवावेति च छन्दसि एकान्याभ्याम् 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 समर्थाभ्याम् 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 एकान्वेति यद्वृत्तान्नित्यम् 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 पूजनात् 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 पूजितमनुदात्तम् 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 काष्ठादिभ्यः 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 सगतिरपितिम् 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 कुत्सने च कुत्सने च कुत्सने च सुप्यगोत्रादौ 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 गतिर्गतौ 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 तिङिचोदात्तवति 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 आमन्त्रितं पूर्वम् आमन्त्रितं पूर्वम् आमन्त्रितं पूर्वम् अविद्यमानवत् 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 नामन्त्रिते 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 समानाधिकरणे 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 सामान्यवचनम् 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 विभाषितम् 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 विशेषवचने
विशेषवचने विशेषवचने बहुवचनम् बहुवचनं बहुवचनं सर्वस्य बहुवचनस्य सर्वस्य बहुवचनस्य सर्वस्य बहुवचनस्य शेषे अहेति चतुर्दश शेषे अहेति चतुर्दश शेषे अहेति चतुर्दश शेषे हेति चतुर्दश शेषे शेषेहेति चतुर्दश शेषेहेति चतुर्दश इति पाणिनीयसूत्रपाठे इति पाणिनीयसूत्रपाठे इति पाणिनीयसूत्रपाठे अष्टमाध्याये प्रथमः पादः अष्टमाध्याये प्रथमः पादः अष्टमाध्याये प्रथमः पादः 74 sutras. So we have Sarvasya Dve, then 21st sutra is Bahuvachanasya Kim. 21st sutra. What is the 21st sutra? Bahuvachanasya Vasnasau. Vasnasau. 41st sutra is Shesha Vibhasha. 61st sutra is Aheti Viniyogecha. So these, after that you have 14 sutras. That is what is Sarvasya Bahuvachanasya Shesha Aheti Chaturdasha. Now here Shesha Vibhasha, how many times it is coming? Anybody has counted? 2 times. 2 times it is coming. So when you are by hearting the sutras, you should know which sutra. Somebody asks Shesha Vibhasha, then you have to ask which sutra, whether first Shesha Vibhasha or second Shesha Vibhasha. Then the next word, which is very often repeated in this, which will cause confusion in this pada, is the word amantritam. There is a word called amantritam. So it where tasya param amreditam. So there is an amreditam is different, amantritam is different. Both are specific words in Vyakarana. Amreditam, amantritam. Vakyader amantritasya. Then you see here one more amantritam will come here. Amantritasya cha is there. Then you have below again we saw 2-3 amantritams. I will just show you. 72 amantritam purvam avidyamanavat. Avidyamanavat is there. Namantrite samanadikarane samanya vachanam. So 1, 2. Total amantrita is coming in many places. We should be very careful. Many amantritas should not get confused with the word amantrita. Balance, I think there are no difficult sutras only in this pada. 8.1 is a very easy compared to 7.4, which had that big sutra. Here we don't have much big sutras here. 7.4 you had the Dadarthi sutra. Like that you don't have sutras here. So any very easy. Hemavati Shankar, I think she's raised her hand. What is the question? This 57, there it is given as avagatehe, but you said agatehe. Avagatehe la. Teshu agatehe. Teshu agatehe. Teshu agatehe. Okay. Teshu agatehe. Teshu. Okay. Thank you. But there it is agate. That it is not agate, it is agate. That's all I said. It is not agate, it is agate. Okay, thank you. Sorry, I got confused. Ram. Anybody else? Okay. So now I think we are practicing which pada we are practicing. 7.4. All of us are practicing 7.4, I think. So we will continue the practice now. People who are ready with 7.4 can raise hands and
I will call one by one. You can recite. It is better you see one. Okay, let me see. Shri Vidya is raised hand. Janaki Rajaram. नमस्ते महोदय। हाँ अथ सप्तमाध्याये चतुर्थः पादः नौचमुपधायाः ह्रस्वः नाग्लोपि नौ पुनः वदतु। नौचयुपधायाः ह्रस्वः Okay. नाग्लोपि शाश्वृदितां Very भ्राजभासभाषदीपजीवमीलपीडा अमन्यतरस्याम् Very लोप good. पिबतेरीच्याभ्यासस्य Very good. तिष्ठतेरित् जिग्रतेर्वा उर्ऋत् नित्यं छन्दसि दयतेर्दिगिलिटि ऋतश्च संयोगादेर्गुणः ऋच्छतिर्ताम् श्रीदृप्रां ह्रस्वो वा केणः न कपि आपोन्यतरस्यां ऋदृशोऽङ्गुणः अस्य ते स्तुख श्वयतेरः पतः पुं वच शीङः सार्वधातुके गुणः। Shall I continue, Mahoday? Okay. Ayangiti upasargad hrasva uhate eterlingi akrit sarvadhatukayor dirghaha chaucha ringrataha ringshayaklingsho गुणोर्ति संयोगाद्योः यङि च ईघ्राध्मोः अस्य च्वौ क्यचि च अशनायोदन्यधनाय बुभुक्षा पिपासा गर्धेषु न छन्दस्य पुत्रस्य दूरस्युर्द्रविणस्युर्वृषण्यतिर्षण्यति अश्वघस्यात् देवसुम्नयोर्यजुषि काष्ठके कव्यध्वरपृतनस्यर्चिलोपः द्यतिष्यति मास्थामित्तिखिति शाचोरन्यतरस्यां धन्यवादः। ददाते क्षम्यतां महोदय। धन्यवादः भगिनी, सम्यक् उक्तं भवत्या, अतीव समीचीनतया उक्तम्। हेमावती भगिनी वदामि वा? कृपया वदतु। शाचोरन्यतरस्यां दधातेर्हिः जहाते शक्त्वी विभाषा छन्दसि सुदित वसुदित नेमदित दिशीय च। स्क्रोल् करोति वा? दोदद्घोः अच उपसर्गार्थः अपोभि सस्यार्धधातुके तासस्त्योर्लोपः ऋच ह एति ईवर्णयोर्दीर्घवेव्योः सनिमीमाधुरफलभषक पतपदामच इस् आज्ञप्रदामीत धम्ब पुनः वदतु। आज्ञप्रदामीत्। एकनिमिषम्, पुनरेकवारं भवती वदति वा? दट् 55 आज्ञप्रदामीत्।
आज्ञभृदामीत् दम्भ इच्छ मुचो कर्म कस्य गुणो वा अत्र लोपोऽभ्यासस्य ह्रस्वः फलादिशेषः षट्पूर्वाः खयः कुहोश्चुः न कवतेर्यङि कृषे छन्दसि दधर्षिर् वो भूतु ते तिक्ते लक्ष्यार्पणीय फण संसनिष्यदत्करिक्र कनिक्रदभरि वृद्धविद्वतो दृश्यते न दृश्यते महोदय दो विद्युतस्तरित्रतः सरीसृपतं वरि वृजन् वृज्यागनीगन्तीति च सारी महोदय उरत् द्युतिस्वाप्योः सम्प्रसारणं व्यथोलिटि दीर्घ इणः किति अत आदेहे तस्मान्नुद्विहलः अश्नोतेश्च भवतेरः ससुवेति निगमे निजां त्रयाणां गुणश्लौ भृङामित अर्तिपिपर भ्रियामित अर्तिपिपर्त्योश्च बहुलं छन्दसि संयतः ओफ पुयञ्जपरे स्रवति धन्यवादाः धन्यवादाः महोदय श्रीविद्या श्रवति शृणोति वदति वा स्रवति शृणोति स्रवति शृणोति द्रवति प्रवति प्लवति च्यवतीनां वा गुणोऽयं लुकोः दीर्घोकितः नीग्वञ्चुस्त्रं सुध्वं शुभ्रं सु कसपदपदस्कन्दां नुगतो नुनासिकान्तस्य जपजभदः दशभञ्जपशाञ्च चरफलोश्च उत्परस्यातः तिच रीघृदुपधस्य च रुग्रिकौच लुकि ऋतश्च सन्वल्लघुनि चम्परेण ग्लोपे दीर्घो लघोः अस्मृदृत्वर प्रथम रदस्त्रिस्पशां विभाषावेष्टि चेष्ट विभाषा we lost you Srividya okay विभाषा वेष्टि चेष्ट्योः ईच गणः anybody who has by hearted the full pada without seeing somebody wants to tell Srividya we lost two sutras can you tell again we got disconnected विभाषा विभाषा वेष्टि चेष्ट्योः ईच गणः नौच निशीनश्चाच्छोषत्पूर्वा स्रवति सप्तदश इति पाणिनीयसूत्रपाठे
सप्तमाध्याये चतुर्थः पादः Have you by hearted the Dadharti Sutra? Yes. Ah, 1 minute. Please tell. 1 minute. Dad, is it? Yeah. Okay. Please tell. दाधर्ति दद्धर्षि बोभूतु ते तिक्ते लस्या पनिफणत् संसनिष्यदत् कनिक्रत् कनिक्रदद्भरिभ्रत् दविद्वतो दविद्युतत्तरित्रतः सरीसृपतं वरीवृजन्मत्पृथ्व्या गणीगन्तीति च उत्तमम् उत्तमं पुरत् बहु भले भले So Vishwanath Mahodaya heard your sutra, Dadharti Sutra. Okay. Next, Srikriti, Narayana, how are you doing? Both doing. Very good, Mahodaya. What you want to do? Can you tell some sutras? I want to hear. Vina Pustakam. Yavat. चतुर्थः पादः पुस्तकं महोदय प्रथमं Memorize na kritam va. Tritiya padah kritam va. आं महोदय अस्तु चतुर्थपादमेव वदतु यतोहि तस्यैव रिविजन् प्रचलति चतुर्थपादमेव इदानीं यावत् शक्ति वदतु अस्तु महोदय अहं पृच्छामि मध्ये मध्ये पृच्छामि भवत् दादर्थि सूत्रं वदतु दाधर्ति दर्धर्ति दर्धर्ति बो भूतु ते चित्ते अलर्षि अभणि भणत् संसनि वृजत् संसनिष्यदत् करिक्रदत् करिक्रदत् कनिग्रदत् भरिभ्रदत् भरिभ्रद् दविद्वतो दविद्युदत् तरित्रतः सरीसृपतं वरीवृजतं भृमृज्या अगनी गन्ति च. See, Narayana, why I ask you to tell Dadharti Sutra? Hearing this, others should get a revision. If you are confusing others, then everybody will get confused. They will also tell incorrectly. So, Srikriti ekvaram punaha prayatnam karotu, shraddhaya nidhanataya vadatu. दाधर्ति दर्धर्ति दर्धर्षि बो भूतु ते तिक्ते लर्षि अपनी फणत् संसनिष्यदत् करिक्रत् कनिक्रदत् भरिभ्रत् दविध्वतः दविद्युतत् तरित्रतः सरीसृपतं वरीवृजत् ममृज्य अगणीगन्तीति च. मर्मृज्यागनीगन्तीति च एवं वक्तुं शक्यते. मर्मृज्यागणीगन्तीति च. महोदय, you are stuck, महोदय. Goda Bhagini. I also lost the connection. I went back. This Zoom, no, it sometimes throws us out. Goda Bhagini, Dadharti Sutram. महोदय दाधर्ति दर्धर्ति दर्धर्षि बो भूतु ते तिक्ते लर्ष्या पनी फणत् संसनिष्यदत् करिक्रदत् कनिक्रदत् भरिभ्रत् दविद्वतो दविद्युतत् तरित्रतः सरीसृपतं वरीवृजन्मृज्यागणीगन्तीति च. Goda Bhagini, I didn't hear you. There is some poor internet connection today from my side. Extremely sorry for that. Already 5 times I have gone out and come back.
गोदा भगिनी, इदानीं you want to वदामि। इदानीं वदतु कृपया, अहं श्रोतुम् इच्छामि। दाधर्ति दर्धर्ति दर्धर्षि वो भूतु ते तिक्ते लर्ष्यापणि हनत् संसनिष्य दत्करि दत्करि कनिक्रदत् हरिभ्रत् दविध्वतो दविद्युतत्तरित्रतः सरीसृपतं विर्जन्मर्मृज्याग्निगतीति च। Last part we can improve. Raghavendra Rao Mahodaya. हाँ महोदय। दाधर्ति दर्धर्ति दर्धर्षिवो भूतु ते तिक्ते लर्ष्यापनी फणत् संसनिष्यदत् करिक्रत् भरिभ्रद्दविध्वतो दविद्युतत्तरित्रतसरीसृपतं वरीव्रजन् मर्मृज्यागनीगन्तीति च। Excellent. Arun Kumar Mahodaya. Dadarti Sutram. महोदय। दाधर्ति दर्धर्ति दर्धर्षि वो भूत ते तिक्ते लर्ष्यापनी फनत् संसनिष्यदत् करिक्रत् कनिक्रदत् भरिभ्रत् दविध्वतो दविद्युतत् तरित्रथः सरीसृपतं वरीवृजन् मर्मृज्या गणी गन्तीति च। Uttamam. Muttulakshmi Bhagini. दाधर्ति दर्धर्ति दर्धर्षि वो भूतु ते तिक्ते लर्ष्यापनी फणत् संसनिष्यदत् करिक्रत् कनिक्रदत् भरिभ्रत् दविध्वतो दविद्युतत् तरित्रतः सरीसृपतं वरीवृजन् मर्मृष्या गणी गन्तीति च। Excellent. Next, Narayan Swami Mahodaya. Will you try? Would you like to try? If you are yet to practice, it's okay. I have not practiced, so I will give it a try No anyway. problem. दाधर्ति दर्धर्ति दर्धीर्षभो भूतु ते तिक्ते आलर्षि आपनी फणात् संसनिष्यदत् करिक्रत् कनिष्क्रदत् भरिभ्रत् दविद्युतत् तरित्रतः सरीसृपतं वरीव्रजत् मर्मृज्य गन्तीति च। You can practice once more. Sonia Bhagini, you want to try? When it's a long sutra, I struggle. Yeah, that is why we are practicing. Only one sutra today we'll practice. Sonia Bhagini, try. Namaskar. Yeah. दाधर्ति दर्धर्ति दर्धर्षि वो भूतु ते तिक्ते लर्ष्यापनी फणत् संसनिष्यदत् करिक्रत् कनिक्रदत् भरिभ्रत् दविध्वतो दविद्युतत् तरित्रतः सरीसृपतं वरीवृजन् मर्मृज्या गणी गन्तीति च। Excellent, Bhagini. Excellent. धन्यवादः। See, only if sometimes we would have practiced, we don't know whether we know it or not. When we tell it out in front of others, we will realize that we know it. Many times it happens like that. Akhila Seshadri. Namaste Mahodaya. दाधर्ति दर्धर्ति दर्धर्षि वो भूतु ते तिक्ते लर्ष्यापनी फणत् संसनिष्यदत् करिक्रत् कनिक्रदत् भरिभ्रत् दविध्वतो दविद्युतत् तरित्रतः सरीसृपतं वरीवृजन् मर्मृज्या गणी गन्तीति च। Excellent. Padmavati Bhagini. Padmavati Bhagini. दाधर्ति दर्धर्ति दर्धर्षि वो भूत ते तिक्ते लर्ष्यपनी फणत् संसनिष्यदत् करिक्रत् कनिक्रदत् भरिभ्रत् दविद्वतो दविद्युतत् तरित्रतः सरीसृपतं वरीवृजन् मर्मृज्या गणी गन्तीति च। Good. Ramakrishna Shastri Mahodaya.
அன்மியூட் பண்ணுங்க, அன்மியூட் பண்ணுங்க. அன்மியூட் ஆக மாட்டேங்கிற. Unable to hear you, sir. You know, something is. I need unmute. Now you can tell, sir. Excellent. Sharada Bhagini. प्रयत्नं करोमि महोदय. दादर्ति दर्दर्ति दर्दर्षि बोभूतु ते तिक्ते लक्ष्यापनीपणत् संसनिष्यदत् करिक्रत् कनिक्रदत् वरिभृदत् विद्वदो दविद्युदत् हरित्रद सरीस्पृतं वरी वृजन् मर्मृज्यागनी गन्धीति च. Okay. One more practice will make you better. धन्यवादाः. Bharaneshwari. नमस्ते महोदय. दादर्ति सूत्रम्. धाधर्दि धर्धर्दि दर्दर्षि भो भूदे दिक्तलक्ष्यार्पणिफनः सत्सनिष्यदत् करिकृद कनिकृद वृद विद्वदोद्व विद्युत्त्रिदत् सरिस्पृद पतन्वरि वृजन्मर्मृज्यागनी गन्धीति च. We have to listen to the audio of Pavan Mahodaya and practice. Practice teva. Okay. Dhanyawadaha. Uma Avadhani. दाधर्ति दर्धर्ति दर्धर्षि भूभूतु ते तिक्तेर्लक्ष्यापनीफणत् संसनिष्यदत् करिक्रत् कनिक्रदत् बरिभ्रद्दविद्वतो दविद्युतत् तरित्रतः सरीसृपतं वरी वृजन् मर्मृज्यागनी गन्तीति च. Excellent, Bhagini. Uma Bhagini. धन्यवादः. Another Uma Bhagini is there in the class. She is on mute, I think. वक्तुं शक्यते वा? श्रूयते. दाधर्ति दर्धर्ति दर्धर्षि भूभूतु ते तिक्ते लक्ष्यापनीफणत् संसनिष्यदत् करिक्रत् कनिक्रदत् भरिस्भृद् दविद्वतो दविद्युतत्तरित्रतः सरीस्पृतं वरीवृजन् मृज्यागनी गन्तीति च. Two more practice, it will sharpen your this one. धन्यवाद. Excellent. Venkatraman, yes. Sonelaniga. Venkatraman Mahodaya, I think he's not there. Radha Bhagini. नमस्ते महोदय. महोदय क्षम्यतां वेङ्कटरामन्. अहं बहिः अस्मि. अस्तु अस्तु, अग्रिमकक्षायाम् अहं शृणोमि. अस्तु अस्तु, अग्रिमकक्षे अहं वदामि.
वदिष्यामि महोदय। अस्तु अस्तु, चिन्ता नास्ति महोदय। राधा भगिनी वदतु। धन्यवादः। नमस्ते महोदय। दादर्ति दर्दर्ति दर्दर्षि भो भूतो ते तिक्तालर्ष्या फणीफणत् संसनिष्यदत् करिक्रत कनिक्रदत् वरिव्रद दविद्वतो दविद्युतत् तरित्रतः सरीसृपतं वरिव्रजन सरीसृपतं वरिव्रजन मर्ममृज्जा गणीगन्तीति च। One or two more practice will bring you, will make you very nice. Okay, sir. धन्यवादाः। धन्यवादः। सर्वेभ्यः नमस्काराः। I think this Dadarti Sutra, if we can master, then Pagrama, in the third pada we have Pagrama. 84th Sutra is also next class. I will ask that 84th Sutra. So next class I am going to ask, I will tell you in 7.4 which are the sutras I am going to ask. Please practice and come. One is Brajabhrasa, 3, Sutra number 3. The next one is Sutra number 34, 334. Please write down. Then 36. Then 45, 54. Sanimima Ghorabala Shakapata Pada. That one. Dadarti we have already practiced today. That also you can include 65. Those who have not told, I will ask again. 81 and 84. These are the sutras. Please, if you practice these sutras, your 7.4 is done. Balance Allah, it is very, very easy. These sutras, the numbers which I gave, please practice and come. Next class, we will do this avarti of these sutras. धन्यवादाः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। राम राम राम। सर्वेभ्यः नमस्काराः। धन्यवादाः। राम राम राम। धन्यवाद। धन्यवादः। राम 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 सर। राम राम राम।